तिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुषः पादोष्येहा भवत् पादोष्येहा विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वा उदयत् पुरुषः पादोष्येहा भवत् पुनः ततो विघ्वं व्यक्रामत्सासनानशने अभि ततो विराडजायत विराजो अधिपुरुषः सजातोऽत्यरिच्यत पश्चात् भूमिमथो पुरः तस्मात् जिज्ञाः सर्वभूतः संभृतं पृखदाज्यम् पशोस्ताश्चक्रे वायव्या नारण्यग्राम्याश्च जे तस्मात् जिज्ञाः सर्वभूतारिचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्दजायत तस्माद्दस्वा अजायन्त जे केचो भयादतः गावोह जग्निरे तस्माज्जाता अजावयः तन्यज्ञं बारहि क्षिप्रौक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे यत्पुरुषं व्यादधुः कतिधा व्यकल्पयन्नामुखं किमस्यासीत् किं बाहु किमुरूपादाउच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागो शूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसेदन्तरिक्षगुंसेष्णो द्यौः समवर्ततात् पद्भ्यां भूमिर्दिशः श्रोत्रान् तथा लोकान् अकल्पयन् यत्पुरुषेणः विखादेवा यज्ञमतन्वतब्बसन्तोष्यासेदाज्यं ग्रेखमैदमः शरद्धवेः सप्ताश्यासन् परिधः सप्तसमिधः सप्ताश्यासन् परिधय स्त्रीः सप्तसमिधः कृताः देवा यद्यन्तन्वान अवदनन् पुरुषं पशुं मा जग्नेन जग्नवयजन् तदेवास्थानि धर्माणि प्रथमान्यासन्नातेहनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्याः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्ततागरे तस्यद्वस्ताभ्यदधद्रूपमेति तन्मर्तस्य देवात्मा जानामग्रे वेदाहमेतं पुरुषं महातन्मादित्यावर्णं तमसः परस्तात् तमेव विदित्वा ते मृत्युमेति तन्ययाः पन्था विद्यते या नान्या प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ते धीरा।